अर्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां वृषवाहनाभ्यां वीरिचि विष्णुवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जय विग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृभ्यां शुभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेत् द्वादशकं नरो यः स सर्वसौभाग्यफलानि
शिवलोकमेति नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्या ऋषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमः स्मृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां वीरिञ्चिविष्णीवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृभ्यां शुभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्यां
पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्या ऋषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां वृषवाहनाभ्यां वीरिञ्चिविष्णीवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंवृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तवृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां शुभापहाभ्यां अशेषलोकैकविशेषिताभ्यां अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां
शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभ्रुभ्यां शुभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठे द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुधराभ्यां नागेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां वृषवाहनाभ्यां वीरिञ्चिविष्णीवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां अतिसुन्दराभ्यां अत्यन्तमासक्तवृदम्बुजाभ्यां अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां शुभापहाभ्यां अशेषलोकैकविशेषिताभ्यां अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां
जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभ्रूभ्यां शुभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्या ऋषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां वृषवाहनाभ्यां वीरिञ्चिविष्णीवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां अतिसुन्दराभ्यां अत्यन्त
स्मृतिसंहृताभ्यां नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्यां विषमेक्षणाभ्यां बिम्बच्छदामल्लिकदामभ्रुभ्यां शुभावती शान्तवतीश्वराभ्यां नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्याम् स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेत् द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्या ऋषकेतनाभ्यां नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्यां वृषवाहनाभ्यां वीरिञ्चिविष्णीवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शंकर पार्वतीभ्याम् नमः शिवाभ्यां अतिसुन्दराभ्याम् अत्यन्तमासक्तवृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां
शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्याम् नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभ्रुभ्यां शुभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेत् द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपूर्धराभ्यां नागेन्द्रकन्या ऋषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां सरसोत्सवाभ्यां नमः स्मृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां वृषवाहनाभ्यां वीरिञ्चि विष्णि
स्मृतिसंवृताभ्यां नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्याम् नमो नमः शंकर पार्वतीभ्याम्। नमः शिवाभ्याम् कलिनाशनाभ्याम् कालकल्याणवपूर्धराभ्याम् कैलासशैलस्थितदेवताभ्याम् नमो नमः शंकर पार्वतीभ्याम्। नमः शिवाभ्याम् शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्याम् स्मृतिसंवृताभ्याम् नमो नमः शंकर पार्वतीभ्याम्। नमः शिवाभ्याम् रथवाहनाभ्याम् रविन्दुवैश्वानरलोचनाभ्याम् राकाशशाङ्काभमुखाम्बुजाभ्याम् नमो नमः शंकर पार्वतीभ्याम्। नमः शिवाभ्याम् जटिलन्धराभ्याम् जरामृतिभ्याम् च विवर्जिताभ्याम् जनार्दनाब्जोद्भवपूजिताभ्याम् नमो नमः शंकर पार्वतीभ्याम्। नमः शिवाभ्याम् विषमेक्षणाभ्याम् बिल्वच्छदामल्लिकदामभूभ्याम् शुभावती शान्तवतीश्वराभ्याम् नमो नमः शंकर पार्वतीभ्याम्। नमः शिवाभ्याम् पशुपालकाभ्याम् जगत्त्रयीरक्षणबद्धवृद्भ्याम् समस्तदेवासुरपूजिताभ्याम् नमो नमः शंकर पार्वतीभ्याम्। स्तोत्रम् त्रिसन्ध्यम् शिवपार्वतीभ्याम् भक्त्या पठेद्वादशकम् नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। नमः शिवाभ्याम् नवयौवनाभ्याम् परस्पराश्लिष्टवपूर्धराभ्याम् नागेन्द्रकन्या ऋषकेतनाभ्याम् नमो नमः शंकर पार्वतीभ्याम्। नमः शिवाभ्याम् सरसोत्सवाभ्याम् नमस्कृताभीष्टवरप्रदाभ्याम् नारायणेनार्चितपादुकाभ्याम् नमो नमः शंकर पार्वतीभ्याम्। नमः शिवाभ्याम् वृषवाहनाभ्याम् वीरीञ्चिविष्णीवन्द्रसुपूजिताभ्याम् विभूतिपाटीरविलेपनाभ्याम्
नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जय विग्रहाभ्यां जम्बारि मुख्यैरभिवन्दिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्च सृष्टि स्थिति संवृताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां शुभापहाभ्यां अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृभ्यां शुभावती शान्तवतीश्वराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेत् द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपूधराभ्यां नागेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शंकर
वृषवाहनाभ्यां वीरिञ्चिविष्णीवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जय विग्रहाभ्यां जम्भारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामधुभ्यां शुभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्याम्। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्याम्। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठे द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। नमः शिवाभ्यां नवयौवनाभ्यां
नाशकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां वृषवाहनाभ्यां वीरिञ्चिविष्णीवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जय विग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामभृभ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां
नमो नमः शङ्कर पार्वतीभ्याम् स्तोत्रं त्रिसन्ध्यं शिव पार्वतीभ्याम् भक्त्या पठे द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुधराभ्यां नागेन्द्रकन्या ऋषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां वृषवाहनाभ्यां वीरिञ्चिविष्णीवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तवृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्कर पार्वतीभ्याम् नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाब्जोद्भवपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्
शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदा मल्लिकदामभ्रुभ्यां शुभावती शान्तवतीश्वराभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धवृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठे द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां वृषवाहनाभ्यां वीरिचिविष्णीवन्द्रसुपूजिताभ्यां विभूतिपाटीरविलेपनाभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्बारिमुख्यैरभिवन्दिताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तवृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपूर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां शुभापहाभ्यां अशेषलोकैकविशेषिताभ्यां अकुण्ठिताभ्यां स्मृतिसंहृताभ्यां नमो नमः शङ्कर पार्वतीभ्याम्। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचना
लोकमेति